प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञां च मञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीड नागावलीडम् पापिष्टा अपेहि मार्गात् द्रुतमतिवचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य कृणोदात् अधिकजवजुषा हस्तिना गृह्यमाण केलीमुक्तोत गोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्याली यथास्त्वं चरणभुवि पुनः निर्गतो वल्गुहासीः हस्तप्राप्योऽपि अगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापात्य भूमौ पुनरभिपततः तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलग महितमहामौक्तिकान् आत्ममित्रे प्रादात्वं हारमेभिः ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गी रभसवृतमनोलोचनाः वीक्ष्य लोकाः हंहोदन्यो हि नन्दो नहि पशुपालाङ्गनाः नो यशोदा नो धन्येक्षणाः स्मः त्रिजगति वयमेवेति सर्वे शंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्द सान्द्रप्रकाशम् गोपेषु त्वं विलासीः न खलु बहुजनैः तावदावेदितो भूः दृष्ट्वा त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दाः विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं च अभिपेदे झट झटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविध रणानि आसतां तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुः अरगमयदयं भूरिशो बन्धमोक्षान् हाधिकष्टं कुमारो सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं
चाणूरं तं करोद्ब्राह्मणविगलदसुं प्रोथयामासि तत्तोर्व्या पिष्टोऽभूत् मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्ददावे कंसः संवार्य तूर्यं कलमतिरविदन् कार्यमार्यान् पितॄन् तान् हन्तुं व्याप्तमूर्तेः तव च समशिषत् दूरमुत्सारणाय रुष्टो दृष्टो दुष्टोक्तिभिः त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्ग दुस्सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिम् आपात्य तस्योपरिष्ठात् त्वय्यापाते तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमः तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायुज्यं तद्वदोत्थ परमपरमियं वासना कालनेमेः तद्भ्रातॄन् अष्टपिष्ट्वा धृतमतपितरो सन्नमन्नुग्रसेनम् कृत्वा राजानाम् उच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानाम् उत्तमं च उद्धवम् अमरगुरोः आप्तनीतिं सखायम् लब्ध्वा तुष्टो नगर्या पवनपुरपते रुन्धि मे सर्वरोगान् नारायण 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 नारायण